भारत प्रशासनस्य ऑपरेशन अजेय इत्यभियानान्तर्गतम् इस्रायेल देशात् भारतीयानां ससुरक्षं प्रत्यागमनमस्ति जायमानम्। 74,200 भारतीयनागरिकान् नीत्वा विशेषविमानं गतरात्रौ नवदिल्लीं प्रति निर्गतमस्ति। इस्रायेल हमास संघर्षे अधुना यावत् 200,000 जनानां मृत्युः। इस्रायेल देशस्य सेना सीरिया देशस्य अलेप्पो विमानपत्तनस्थानके विस्फोटाक्रमणं कृतम्। लेबनान इत्यत्र हिजबुल्लाह इत्यस्य सैन्यस्थलेषु अपि कृतः प्रहारः। गाजा क्षेत्रे आक्रमणकारणात् स्थितिः भयावहा। वित्तमन्त्री पदासीना निर्मला सीतारामन वर्या मोरक्को देशे CII इत्यत्र संबोधनं विहितवती। सा 30-उत्तर-2000 यावत् सतत विकासलक्ष्यप्राप्तये निजक्षेत्रस्य सहयोगाय कृतवती आह्वानम्। विदेशमन्त्री डॉ एस जयशंकरः अद्य वियतनाम सिंगापुरयोः 6-दिवसीययात्रायाम् अद्य निर्गमिष्यति। द्विपक्षीय सहयोगं वर्धनार्थं विशेषबलं तत्र प्रदास्यते। प्रधानमंत्री मोदी अन्ताराष्ट्रियायाः ओलम्पिक समितेः 41-अधिकैकशततमस्य सत्रस्य कृतवान् उद्घाटनम्। सत्रे एतस्मिन् अन्ताराष्ट्रियायाः ओलम्पिक समितेः सदस्येभ्यः महत्वपूर्णोपवेशनं भवति। ICC एकदिवसीय विश्वचषक स्पर्धायां पाकिस्तानदलं भारतेन तत्र पराजितम्। अहमदाबाद नगरे 7 स्तोभैः भारतस्य जयः। प्रधानमन्त्रिणा अभिनन्दिताः क्रीडकाः। अद्य इंग्लैंड अफगानिस्तान दलयोः भविष्यति स्पर्धा। अद्य शारदीय नवरात्रिपर्वणः जायते शुभारम्भः। प्रथमदिवसे मातुः शैलपुत्र्याः क्रियते पूजार्चनं। प्रातः कालादेव मन्दिरेषु भक्तजनानां सम्मर्दः दृष्टिगोचरः अस्ति। अभिवादये, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् GD न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तृतीकृताः। भारत प्रशासनस्य ऑपरेशन अजेय इत्यभियानान्तर्गतम् इस्रायेल देशात् भारतीयानां ससुरक्षं प्रत्यागमनं जायमानमस्ति। इस्रायेल हमास संघर्षे शनिवासरे रात्रौ 74,200 भारतीयनागरिकान् नीत्वा विशेषविमानं नवदिल्लीं प्रति निर्गतमस्ति। अस्मिन् क्रमे तेल अवीव इत्यस्मात् भारतीयानां तृतीयसमूहः विशेषविमानव्यवस्थया गतरात्रौ नवदिल्लीं प्राप्तवान्। अस्मिन् समूहे 97,100 भारतीयाः सम्मिलिताः आसन्। केन्द्रीयमन्त्री कौशल किशोरः इस्रायेल देशात् आगतानां भारतीयनागरिकाणां विमानपत्तने स्वागतं विहितवान्। तेन उक्तं यत् प्रधानमन्त्री नरेन्द्र मोदी देशस्य नागरिकाणां सेवायै समर्पितः अस्ति। तस्य समर्पणकारणादेव भारतीयनागरिकाणाम् इस्रायेलतः ससुरक्षं निष्कासनं जायमानमस्ति। इस्रायेल हमास मध्ये संघर्षः जायमानः अस्ति। एतस्मिन् संघर्षे साम्प्रतं यावत् पैलेस्टाइन देशीयाः 50,000 जनाः मारितं गताः इति आकल्यते। अपरत्र इस्रायेल देशीयाः तावत् प्रायः 1300 जनाः मारितं गताः सन्ति। मृतकानां संख्या एताः समेत्य सहस्रशः आहतानां संख्या वरिवृध्यते एव। वित्तमन्त्री पदासीना निर्मला सीतारामन वर्या मोरक्को देशे CII इत्यत्र संबोधनं विहितवती। सा 30-उत्तर-2000 यावत् सतत विकासलक्ष्यप्राप्तये निजक्षेत्रस्य सहयोगाय आह्वानं कृतवती। ध्येयास्पदं यत् भारतस्य अध्यक्षतायां G20 इत्यस्य दिल्ली घोषणापत्रे सततविकासलक्ष्याणि प्राशासनिक निजनिवेशयोः सहयोगं प्राप्तुम् आह्वानं कृतमस्ति। कोविड संक्रमण कारणात् विकासशील देशैः सतत विकासलक्ष्याणां कृते प्रत्येकवर्षं $2.5 ट्रिलियन इति राशेः अपेक्षया अधुना $3.9 ट्रिलियन मितराशेः निवेशः करणीयः भविष्यति। एवं च भारतेन G20 इत्यस्य अध्यक्षतायां विकासशील देशानाम् अर्थव्यवस्थाभ्यः ब्लेडिंग फाइनान्स इत्येतत् नवप्रारूपं विश्वाय समर्पितमस्ति।
मुम्बईनगरस्य जियो वर्ल्ड सेंटर इत्यत्र आयोजितस्य अन्ताराष्ट्रियायाः ओलम्पिक समितेः 1,40,000-तमस्य सत्रस्य उद्घाटनं प्रधानमन्त्री नरेन्द्र मोदी कृतवान्। सत्रे एतस्मिन् अन्ताराष्ट्रियायाः ओलम्पिक समितेः सदस्येभ्यः महत्त्वपूर्णोपवेशनं भवति। ओलम्पिक क्रीडायाः भविष्यगताः महत्त्वपूर्णाः निर्णयाः एतस्मिन् सत्रे गृह्यन्ते। भारतं द्वितीयवारं प्रायः 40 वर्षाणाम् अन्तरालस्य अनन्तरम् एतस्य सत्रस्य आयोजनं कृतवत्। इतः पूर्वं 83,1विंशतिशततमाब्दे नवदिल्ल्याम् अन्ताराष्ट्रियायाः ओलम्पिक समितेः 86तमम् अधिवेशनम् आयोजितमासीत्। भारते आयोजितस्य अन्ताराष्ट्रियायाः ओलम्पिक समितेः एतत् सत्रं वैश्विकसहयोगस्य प्रवर्धनार्थं क्रीडायाम् उत्कृष्टतायाः उत्सवाचरणाय मैत्रीसम्मानकुशलता प्रापणाय ओलम्पिक इत्यस्य आदर्शानामग्रे सारणाय समर्पणस्य प्रतीकरूपेण समुद्धृतमस्ति। अस्मिन् सत्रे अन्ताराष्ट्रियायाः ओलम्पिक समितेः अध्यक्षः थॉमस् बॉक इत्येषः अथ अन्ये सदस्याः अपि भारतीयक्रीडकाः प्रमुखजनाः भारतीय ओलम्पिक संघस्य विभिन्न क्रीडासंघानां च प्रतिनिधयः भागं गृहीतवन्तः। प्रधानमन्त्री नरेन्द्र मोदी तावदत्र उक्तवान् यत् भारतं स्वधरायाम् ओलम्पिक प्रतियोगितानाम् आयोजनाय नूनम् उत्साहितमस्ति। साल 2036 में भारत में ओलंपिक्स का सफल आयोजन हो, इसके लिए भारत अपने प्रयासों में कोई कमी नहीं रखेगा। ये 140 करोड़ भारतीयों का बरसों पुराना सपना है, उनकी आकांक्षा है। इस सपने को अब हम आप सबके सहयोग से पूरा करना चाहते हैं और 2036 ओलंपिक से भी पहले भारत साल 2029 में होने जा रहे यूथ ओलंपिक्स की मेजबानी करने को भी इच्छुक है। अन्ताराष्ट्रियायाः ओलम्पिक समितेः अध्यक्षः थॉमस् बॉक इत्येषः अपि स्वसम्बोधने क्रीडासंसारे भारतस्य वर्धमानं सम्यक् प्रदर्शनं प्रशंसितम्। तेन प्रधानमन्त्रिणः नरेन्द्र मोदिनः नेतृत्वे भारते क्रीडागतिविकासः अपि अभिनन्दितः। प्रधानमन्त्री नरेन्द्र मोदी ह्यः अन्ताराष्ट्रियायाः ओलम्पिक समितेः 1,40,000-तमस्य अधिवेशनस्य उद्घाटनं विहितवान्। अस्मिन् विषये केन्द्रीय सूचना प्रसारण क्रीडा मन्त्री अनुराग सिंह ठाकुरः कथितवान् यत् भारतप्रशासनेन क्रीडाक्षेत्रे कथं पदकार्जनम् आधिक्येन प्राप्यमाणं स्यात् अथ कथमिव अन्येषां क्रीडासंस्थानां रुचिः अपि एतस्मिन् वर्धमाना स्यात् एतस्मिन् विषये कार्यं विधीयते। इंटरनेशनल ओलंपिक कमेटी का सेशन भारत में मुंबई में हो रहा है और आज शाम को देश के यशस्वी प्रधानमंत्री नरेंद्र मोदी जी भी आईओसी के सेशन में आएंगे। 141st सेशन है और मैं यही कहना चाहता हूं, जो भारत के बढ़ते कदम खेलों में है और भारत सरकार का जिस तरह से खेलों के प्रति योगदान रहा है, खेलों के जगत में बहुत तेज़ी के साथ इंफ्रास्ट्रक्चर बना रहे हैं, मेडल्स की टैली बढ़ रही है और भारत नई ऊंचाइयों पर जाने के लिए, नए आयोजन के लिए भी तैयार दिखता है। अधुना अल्पविरामस्य अनन्तरं पुनः मिलामः GT न्यूज़ वाहिन्यामेव। थिंक IIT, थिंक विद्या मंदिर, थिंक IIT, थिंक विद्या मंदिर, थिंक IIT, थिंक विद्या मंदिर। मैं क्या जी, सब जानते हैं, जहां दिखे मारियो, अपना समझ के खा लियो। पुनरपि स्वागतम्। विदेशमन्त्री डॉक्टर एस जयशंकरः वियतनाम सिंगापुरयोः 6 दिवसीय यात्रायाम् अद्य निर्गमिष्यति। यात्राक्रमे द्विपक्षीय सहयोगं वर्धयितुं विशेषबलं प्रदास्यते।
अद्यारभ्य दिवसत्रयाय विदेशमन्त्री वियतनाम देशे स्थास्यति। पूर्वं प्रति कार्यपरा दृष्टिः इत्येतां नीतिम् अवलम्ब्य एषा यात्रा विदेशमन्त्रिणः विशिष्टास्ति। भारत श्रीलंका देशयोः मध्ये उच्चगतिक नौकायान सेवा ह्यः प्रभृति प्रारब्धा। तमिलनाडुस्थात् नागपट्टनम इत्याख्यात् जलपोताश्रयस्थलात् श्रीलंका देशस्य कंकेसेतुराई इत्येतत् जलपोताश्रयस्थलम् अन्ताराष्ट्रीय नौकायान सेवायाः शुभारम्भं दृश्यश्रव्यप्रणालिकया पोत परिवहन जलमार्ग मंत्री सर्वानंद सोनोवालः, विदेशमंत्री डॉक्टर एस जयशंकरः श्रीलंका देशस्य पोत परिवहन मंत्री कृतवन्तः। अस्याः सेवायाः आरम्भानन्तरं युगपत् सार्धैकशतं जनाः गन्तुम् आगन्तुं च शक्नुवन्ति। एवं श्रीलंका देशस्य जाफना नगरं प्राप्तुं होरात्रयत्रयावधिः साम्प्रतं यापनीयः स्यात्। वस्तुतः एतेन प्राचीनसमुद्रमार्गः एव कथञ्चित् पुनः आरब्धः स्यात्, येन देशद्वयमध्ये धार्मिकपर्यटनं वाणिज्यादिकं च प्रवर्धितं स्यात्। प्रधानमंत्री नरेंद्र मोदी दृश्य श्रव्य प्रणालिकया भारत श्रीलंका देशयोः नौकायान सेवारम्भम् आलक्ष्य देशद्वय जनान् वर्धापितवान्। तेन उक्तं यद् अनेन पारस्परिकः सम्बन्धः द्विदेशगतः नूनम् इतोपि दृढः स्यात्। लोकसभाध्यक्षः ओम बिरला इत्यसौ ह्यः ब्राजील देशस्य संसदे P20 इत्यस्य अध्यक्षतां समर्पितवान्। दिल्ल्यां नवमस्य G20 संसदीयाध्यक्षशिखर सम्मेलनस्य सफलसमाप्तेः अनन्तरं बिरला इत्यसौ ब्राजील देशस्य प्रतिनिधिसङ्घस्य अध्यक्षाय लेखकाय सीजर पेरेरा डी लीरा इत्यस्मै अध्यक्षपदं समर्पितवान्। P20 शिखर सम्मेलनस्य समापनसत्रे लोकसभायाः अध्यक्षः ओम बिरला अवदत् यत् P20 इत्यस्य शिखर सम्मेलनस्य समये सर्वे संसत्सदस्याः संयुक्त वक्तव्यं प्रदत्तवन्तः इति अतीव गौरवस्य विषयः। वस्तुतः एवमाचरणं संसदां साधारणप्रतिबद्धतां प्रतिबिम्बयति इति। बिरला इत्यनेन उक्तं यत् अस्मिन् द्विदिवसीय सम्मेलने वर्तमान वैश्विकाह्वानानां विषये चर्चा प्रामुख्येन जाता। ICC एकदिवसीय विश्वचषक स्पर्धायां पाकिस्तानदलं भारतेन अनारतं अष्टमवारं पराजितम्। अहमदाबाद नगरस्य नरेंद्र मोदी क्रीडाङ्गणे भारतेन स्वविपक्षः 7 स्तोभरक्षापुरस्सरं पराजितः। 92,100 धावनाङ्कानां लक्ष्यानुसरणं कृत्वा भारतेन दलनायकस्य रोहित शर्मणः अद्भुतप्रदर्शनं विशिष्टमासीत्। ततः पूर्वं जसप्रीत बुमराह इत्यस्य अतिविशिष्टं प्रदर्शनं स्पर्धाविशेषे चित्ताकर्षकं सिद्धम्। तावत् प्रधानमन्त्रिणा नरेंद्र मोदिना अपि एतं जयम् आलक्ष्य क्रीडकाः अभिनन्दिताः। प्रियदर्शकाः, अद्य शारदीयनवरात्रपर्वणः शुभारम्भः जायते। प्रातःकालादेव मन्दिरेषु भक्तजनानां सम्मर्दः दृष्टिगोचरः अस्ति। अवधातव्यमस्ति यत् नवरात्रिपर्वणः 9 दिवसेषु मातुः दुर्गायाः नवस्वरूपाणां पूजनमर्चनं च अनुष्ठीयते। अद्य प्रथमे दिने कलशस्थापना क्रियमाणास्ति, यत्र मातुः प्रथमस्वरूपस्य अर्थात् शैलपुत्र्याः पूजनं सश्रद्धं क्रियते। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।